ஸ்ரீ சங்கரர் அருளிய ஸ்ரீ கணேச பஞ்சரத்னம். முதாக்கராத்தமோதகம் சதா விமுக்தி சாதகம் கலாதராவதம்சகம் விலாசிலோகரக்ஷகம். முதாக்கராத்தமோதகம் சதா விமுக்தி சாதகம் கலாதராவதம்சகம் விலாசிலோகரக்ஷகம். अनायकैकनायकं विनाशिदेवदैत्यकं नतासुपासुनाशकं नमामि तं विनायकम्। न तेतरादिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्जरं न तातिकापदुत्तरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरं। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरे दरोदरं वरं वरेव भक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरं नमस्करोमि भास्वरम्। अगिञ्जनार्तिमार्जनं सिरन्दनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रभञ्जनासभीषणं धनञ्जयादिभूषणं कबोलतानवारणं भजे पुराणवारणम्। अकिञ्चनार्तिमार्जनं सिरन्दनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनासभीषणं धनञ्जयादिभूषणं कबोलतानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्ति मन्दकान्तकात्मजं चिन्त्यरूपमन्दहीन मन्दराय कृन्दनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां रमेव तन्तमेव तं विचिन्तयामि सन्ततं तमेकतन्तमेव तं चिन्तयामि सन्ततम्। महागणेश पञ्चरत्न मातरेण योन्वहं प्रजल्पति प्रपादके हृदि स्मरन् गणेश्वरं। महागणेश पञ्चरत्न मातरेण योन्वहं प्रजल्पति प्रपादके हृदि स्मरन् गणेश्वरं। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरुष्टभूतिमभ्युपैति सोचिरात्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्।